ॐ ह्रीं गुरवे तस्मै नित्यं इष्टदेव स्वरूपिणी यस्य वाकस्मितं हन्ति विषसंसारसंगकं श्रीमत्सुरासुराराध्य चरणं मुहुर्हृदयं चराचर जगद्धात्री इष्टदेवी परमान्नहम्। ॐ ह्रीं काली तारा महामित्रा षोडशी भुवनेश्वरी भैरवी श्रीनमस्ता च विद्वाधुनावतीस्तथा बगला सिद्धविद्वा च मतङ्गी कमलात्मिका एतादश महाविद्वा सिद्धविद्वा प्रकीर्तितः। ॐ ह्रीं आत्वास्तत्रम् ॐ नमः आत्वा वै श्रीमद्वात्सप्रभस्वामी आत्वास्तत्र महाफलं जपठेत् सततं भक्त्वा स एव विष्णुवल्लभं मृत्युव्याधिभयं तस्य नास्ति किञ्चित् बलं युगे अपुत्रा लभते पुत्रं श्रीवत्स श्रवणं यदि दौर्वासवन्दनामुक्ति विप्राकत्रां श्रतं यदि मितवत्।